पुनः ततो विषम्यत्रमश्चासनानोतने अभि ततो विराजनायक विराजो अधिपूरुषः तस्मादज्ञासवहुतः संवृतं स्वराजं वसुमुदाग्रेमायुव्यानारण्याग्राम्यास्तुरे तस्मादज्ञासवहुतः रूजसामानिजगिरे सन्नागुंसिरगिरे तस्मादायक तस्मादस्मा अजायन्त देकेशो भयादतः गावो जगिरे तस्मादाता अजावयः तं यज्ञं वहति न पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारुषयस्तरे तत्पुरुषं जगदोखनिधागकल्पयन् मुखं किमशादित्यं बाहु किमरुकाल उच्यते ब्राह्मणस्यो मुखमासीत् बाहु राजन्यकृतः पुरो तदस्य गतवैश्य मध्वागुशोजो अजायत चन्द्रमा मनसो जातुरचो